आदौ निर्विघ्न परिसमाप्ति अर्थं श्री महागणाधिपति पूजा करिष्ये। यजमानस्य कुमारस्य जातकर्म नामकरणान्न प्रासनचौलोकमेनाभिये कर्मभिः संस्पृश्यमानस्तवङ्गमेतदादो सिद्ध्यर्थं प्रत्यर्थं शान्त्यर्थं अभ्युदयार्थं च महाजने सह स्वस्ति पुण्याः वादनं आपो भूर्भुवस्सु पराभवों गङ्गे देवरे चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी सन्निधिं कुरु आयान्तु श्रीदेवपूजार्थं दुर्दक्षयकालकाः कलशोदकेन देवम् आत्मानं पूजाद्रव्याणि संप्रोक्ष्य कलशोदकेन देवमात्मानं पूजाद्रव्याणि संप्रोक्ष्य ओम गणानां त्वा गणपतिं हवामहे कविं कवीनां उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतभिः सेदसादनं श्रीमहागणाधिपतिं साकं साकं पत्नीपुत्रपरिवार समेतं हरिद्रबिम्बे सुमुखं श्रीमहागणाधिपतिम् आवाहयामि स्थापयामि पूजयामि ओम असुरे देवप्रस्मात् दक्षपुरप्राणमहेनो देहि भोगम् ज्योत्पस्ये मसूर्यवज्रं नमोते प्रयाण स्वस्ति अमृतं मे बिम्बेस्मिन् सन्निधिं कुरु अस्तिरो भवा वरदो भवा सुमुखो भवा सुप्रसन्नो भवा स्थिराचरं कुरु तदङ्गध्यानम् शुक्लां वरधरं विष्णुं शुचवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगणानाम् एकदन्तमुपास्महे श्रीमहागणाधिपतये नमः ध्यायामि श्रीमहागणाधिपतये नमः आवाहयामि श्रीमहागणाधिपतये नमः नवरत्नहेमगजसंहारणार्थे अक्षतान् समर्पयामि श्रीमहागणाधिपतये नमः पादयोः पाद्यं समर्पयामि श्रीमहागणाधिपतये नमः हस्तयोः अर्घ्यं समर्पयामि श्रीमहागणाधिपतये नमः ओमस्यमिनमोरहस्तस्य भाजगदेहनः उषधीरपमाननः तस्थारङ्गमामभोजस्य क्षयाय यन्वथागोधनगधातनः श्रीमहागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि वस्त्रम् अभिवस्त्रासुपत्रान्यरशाभिदेनो सुदघानां पूजमानाः वयन्त्रावृत्तवेनो यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यन्तहजं पुरस्तादो आयुष्यमक्रियं प्रवन्तु शुभ्रं यज्ञयामि गन्धद्वारान्तरादृशान्त्यपुष्टान्क्लेशनीः ईश्वरीं सर्वभूतानां तामिह पप्पये श्रीमारोहं पुष्पणीः हलास्य पुण्डरीः कालसमुद्रस्य गभायिमे श्रीमहागणाधिपतये पूजयामि ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णुवे नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विघ्नाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दस्पर्क्युद्भवेर्दिव्यैर्नानागन्धैरुजुञ्जुतः अग्नेकस्तरवदेवानां धूपोऽयं प्रतिगृह्यतां श्रीमहागणाधिपतये परिमलधूपमाघ्रापयामि साध्यं द्रवत्तसंयुक्तं मन्यनायोजितं प्रियं गृहाणमङ्गलं दीपं त्रयीयज्योतिर्नमोऽस्तुते श्रीमहागणाधिपतये नमः प्रत्यक्षसाक्षात् दीपं दर्शयामि धूपदीपवस्तु अमृतोपस्तरणमसि श्रीमहागणाधिपतये नमः यथाभागं गुणखण्ड स्वाहा ओम बाणाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये वामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि ताम्बूलं पूगेबूलं प्रतिगृह्यतां श्रीमहागणाधिपतये नमः मुकुटद्यर्थं ताम्बूलं समर्पयामि ताम्बूलद्रवणानन्तरं शुद्ध आचमनीयं समर्पयामि ओम सम्राज्ञ धूमकेतुर्गणाध्यक्षभारचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशेतानि नामानि यः चुरयादि विद्यारम्भे विवाहेत प्रवेशे दुर्गमेधानन्द्रामे सर्वकार्येषु विघ्नस्तस्य न जागते तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तु प्रचोदयात् नमो प्रातपतये नमो गणपतये नमो ब्रह्मपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शवसुताय श्रीवरदमूर्तये नमो नमः श्रीमहागणाधिपतये नमः नमः पादारविन्दयोः वेदोक्तदिव्यसुवर्ण मंत्रपुष्पांजलिं समर्पयामि पूर्वक साष्टांग नमस्कारान् समर्पयामि वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा आयुर्देहि यशो देहि श्रियं सौख्यं च देहि मे पुत्रान् पौत्रान् पौत्रांश देहि मे गणनायका श्रीमहागणाधिपतये नमः अनेक कोटि
अपराध प्रार्थना नमस्कारं समर्पयामि यस्य स्मृत्यात् रामोक्तम पूजा क्रियात् शून्यं सम्पूर्णधाम्यात् सद्यो वन्दे नमस्कृतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणादिवा यत्पूजितं मया देव परिपूर्णं तदत्तुते अनयाध्यान आवाहनात् षोडशोपचार पूजयात् भगवान् सर्वात्मकः श्री महागणाधिपति सुप्रीत सुप्रसन्नवरदो भवतो उत्तरे शुभकर्मण्य विक्रमत्वे भवन्तो प्रभन्तो उत्तरे शुभकर्मण्य विघ्नमस्तु श्री महागणाधिपति प्रसादं शिरसा गृह्णामि सहस्रपरमादेवी शतमूलाधराण्डुरा सर्वं हरतमे पापं दूर्वादुष्मत्पनाशनी श्री महागणाधिपति देवता अनुग्रह सिद्धिद्वारा संकल्पित सकल कार्येषु सर्वत्र दिग्विजयता सिद्धिरस्तु ओम प्रथमान्यासं देहनागं महिमानसंदे त्रपूर्वे साध्यासंदेवाः गणपतिं यथास्थानम् उद्वासयामि शोभनार्थे क्षेमाय लाभाय पुनः आगमनाय भूभाण्ड आत्मद्रव्य पदार्थस्तर देह दुत्यर्थं स्वस्ति पुण्याः वाचनं करिष्यर्देवेक्षण क्रियताम् ओम तथा प्राप्तवन्तु भवन्तः प्राप्तभामा ओम पुण्याहं दीर्घमायुरस्तु शिवा आपस्सन्तु सौमनश्च भस्तु अक्षरञ्जारिष्टञ्जास्तु ओम अच्युतप्राच्युतप्रणिमेधा सोच्चता अच्युतपुत्रका उद्दावरुणधृष्टवच्चता अच्युतप्राच्युता गन्धद्वानान्तरादृशा नित्यभाशुभाशुभरा प्रवर्तन्ते तमहमोङ्कारमादिं कृत्वा भवद्भिः अनुज्ञातः पुण्यं पुण्यात्रम्बस्ये माक्षधरीरत्र श्रीरङ्गैः स्तुष्टवागमसर्धनोमे विषयमदेवहितं निदायोः त्रिविणोदात्रिविणधस्रस्य त्रिविणोदाचरणस्य प्रियं दत्तादु सवितानस्सुमतसर्पदा आदिं सवितानो राजतां दीर्घमायुः नमो नमो भवतु जायमानोन्नान् तपस्याभ्यस्त्वैत्वकं सुकृते जातवेद कुलोकमग्ने प्रमस्योरम् अस्मरकं समुद्रनं वीरवन्धोमन्त्रकं वैर्नसते स्वस्ते सन्तासञ्चामेदुषा प्रजामा युद्धनं च दक्षिणकलसमादाय प्राक्कलसे किञ्चित् किञ्चिदुदकन्निनयति दीर्घमायुरस्तु मनस्समाधीयतां समाहितमनसस्मः प्रसीदन्तु भवन्तः प्रसन्नात्मः शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अभिक्रमस्तु आयुष्यमस्तु आरोग्यमस्तु स्वस्तिसुमङ्गलमास्तु कर्मसमृद्धिरस्तु पुत्रसमृद्धिरस्तु वेदसमृद्धिरस्तु शास्त्रसमृद्धिरस्तु गृहे धनधान्य समृद्धिरस्तु ईशान्यां महेन्द्रेजे असरेतराहवेदसोमवेदादित्यपुरोगा सर्वे ग्रहा प्रियन्तां तिथिकरणमुहूर्त जन्मनक्षत्र दिग्देवता प्रियन्तां नैऋत्यादिशि शाम्यन्तु घोराणे शाम्यन्तु पावाने शाम्यन्तु यतयः प्रथमकलसे शुभानि वर्तन्तां शुभा नमस्सन्तु शुभाभूषणे सन्तु शुभरस्तु उत्तरोत्तरा शुभाक्रिया सम्पन्नता भक्तिपुरोगा विष्णुदेवास्ति प्रियन्तां माहेश्वरे पुरोगा मातरं प्रियन्तां इन्द्रपुरोगा भर्त्रा प्रियन्तां वशिष्ठपुरोगा अर्चकरा प्रियन्तां श्रीविष्णुपुरोगा सर्वे देवास्ति प्रियन्तां आदित्यपुरोगा सर्वे ग्रहा प्रियन्तां ऋषयश्छन्दागस्त्याचार्या वेदाज्ञा दक्षिणाच्च प्रियन्तां ब्रह्मज ब्राह्मणाच्च प्रियन्तां ब्रह्मा विष्णु महेन्द्राच्च प्रियन्तां श्रद्धामेधे प्रियतां प्रियतां भगवान् नारायणः प्रियतां भगवान् स्वतः प्रपितामहः सत्या एता आचरस्सन्तु पुण्याः कालावाच्यन्तां उद्गादेव सपदेशामगाय सभोगस्वस्य भवन्तो ब्रह्मतो भोगस्वस्ति अभ्यामस्त्वं समया भवाचमानो मन्त्रं सनधेः द्वासाहं भूया सर्वां बुद्धिमत्नोति सर्वां बुद्धिमत्नोति एवं वेद अभ्यासमर्प्ये नमः ओम सत्यामित्रं देवमित्रं दैन्नो स्तोनु राधा विशामतेन प्रसतं शृणोत्र करसे योगवत् ईसा दोनों ले एक आगे सामने वाला एक ऊपर ऐसा कलसे मुखदम कलसाम धरे तो स्वस्ति पुण्याः समृद्धिरस्तु वर्षशत संपूर्णमस्तु कस्य वंशाभिवृद्धिरस्तु कस्य वंशाभिवृद्धिरस्तु शांति पुष्टि तुष्टिश्चास्तु सुभगं शुभमस्तु पुनर्भिको प्राप्तेन सत्यप्रदाभायं सुजन्मानुष्यपादकाः अग्निश्रवा वृद्धां संशुद्धा नमस्तु इंद्र शुद्धो रागे शुद्ध शुद्धा विरुद्धे शुद्धो रेन्विधानेन आत्मानं पुरते सदा तेन सहस्रधारेण पापमान्यं पुरुन्तमा प्राजात्यं पवित्रं जुदोद्यां कुमहिर्मयं तेन ब्रह्मविदोयं भूतं ब्रह्मणे महेन्द्रस्वेते सहनापराधो सोमसुत्यां यमराजा प्रभुणाभिपुनादो मार्त्येन्तां दक्षिणायां दिशमासायां पितरो मार्त्येन्तां उदीच्या दशग्रहा पशवो मार्त्येन्तां उदीच्या दस्यापा ओषधयो वनस्पतयो मार्त्येन्तां ऊर्ध्वायां दिशेज्ञः संवत्सरो चित्रपतिर्मार्त्येन्तां एतेभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नानानामभ्याते लक्ष्मीनारायण उमामहेश्वरादित्याधर्मकर्ण्यं तुभ्यमहं सम्प्रददेन ममावों वास्तोस्पदे प्रजाते कृष्णाष्टावेदो हरमेवो भवानः यद्वे महे वास्तोस्पदे प्रजातकं सदा वेदक्षेमहिर्मया गातुमत्या महक्षेमोदयो गेवरुन्नो योजम्पाद स्वस्तिभिस्तदानः वास्तोस्पदे सारूपाण्या विसंसखा सेवेदनो
पूर्वसंकल्पानुसारेण आयुरारोग्यैश्वर्या धूमध्वजं लोहिताक्षं सप्ताख्य सर्वकामदम् आत्माभिमुखभासेन मे मध्यायन्तु दासनम् एष हि देवप्रदशो रसर्वा पूर्वो जातस्वगर्भे अन्तः मे मम अभिमुखो भव सुमुखो भव सुप्रसन्नो भव यतोऽल्पजिह्वयाः विगृहाणा ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ अग्नये नमः हुतवहाय नमः हुताशने नमः कृष्णवर्त्मने नमः देवमुखाय नमः सप्तजिह्वाय नमः वैश्वानराय नमः हनुमतेनुमन्यस्व सरस्वतेनुमन्यस्व देवसवितः प्रसूवा एकं द्वे त्रीणि सुश्रुवा त्रिपर्यक्तिकृत्वा प्रोक्ष्या श्रोमत्तरदोर्धाया दर्भार्कसन्तुष्टस्याग्नौ प्रहरति आज्यमात्रम् इदन्न मम एकं द्वे त्रीणि चत्वारि ॐ सोमाय स्वाहा ओम एकं द्वे त्रीणि चत्वारि सोम नमः ओम पुनरूर्ध्यानमन्नस्व पुनरग्नैषायश पुनर्नपाहि विस्मद स्वाहा अग्नय इदन्न मम सहरय्यानिमत्तस्व देवन्मस्मधारया स्वाहा परादित्याय दिवेश भगने स्वाहा आदित्याय दिवे भगने नमः भूर्भुवस्सुवश्चन्द्रमसे नक्षत्रेभ्यश्च दिग्भ्यश्च भगने स्वाहा चन्द्रमसे नक्षत्रेभ्यो दिग्भ्यो भगने नमः पाहिनो अग्नयेनसे स्वाहा पाहिनो विश्ववेदसे स्वाहा यज्ञं पाहि भावसो स्वाहा सर्वं पाहि सदक्तो स्वाहा पाहिनो अग्नयेया पाह्योदब्दीया पाह्योज्जन्द्रीया पाहिकेभ्यश्च सर्वभिर्वसो स्वाहा पुनर्नपाहि विश्वः स्वाहा सहरय्यानिमत्तस्व देवन्मस्मधारया विश्वसूर्या विश्वरस्त्र स्वाहा अग्नये नमः ॐ भूस्वाहा अग्नये नमः भुवस्वाहा वायवे नमः सुवस्वाहा सूर्याय नमः भूर्भुवस्सुवस्वाहा प्रजापतय नमः मतेर्नमङ्गुस्थाः सरस्वतेर्नमङ्गुस्थाः देवसवितः प्रासामीः अनेन परेश्वर सुमेनातो यज्ञेश्वरार्पणमस्तु इसके जातकर्म करिष्ये जातं नाथ सप्रेणाभिवृष्या दिवस्परे प्रथमं यज्ञे अग्निरस्पति जन्मने जातं सुभृतं वृत्ता वृत्ता देनाम परमङ्गहायं वृत्तादमुं सक्रः बभूथा समुद्रेत्वा मना हिरण्यं निष्टर्गं ग्रन्थं पद्मा वदायोत्तरे पुत्रे कुमारं प्रासयित्वा ओम मेधान्ते देवस्य विदा मेधां देवी सरस्वती मेधान्ते अस्मिकरस्रजा मेधां मे अस्मिना देवान्ते पुष्करस्रजा सत्पुष्ट गोष्ठे वारणये धर्म्यो वारणये दो एकमायो यस्मै तत्परप्रज्ञाय यमच्चोयशो ऐसा करो ओम उत्तरयामास ओम आरोग्य ऐश्वर्याभिवृद्ध्यर्थम श्री मास नामना श्री मास नाम कौन सा मास में जन्म इधर इसमें भी श्री जनार्दन नामासु श्री नक्षत्र नामना श्रवण नक्षत्र श्रवण नक्षत्र नामासु श्री व्यावहारिक नामना श्री का पूरा बाद में हमने एंड में श्री एक बार श्री लिखने के बाद श्री व्यावहारिक
नाम्ना नाम्ना नामासु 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 श्री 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 नामत्रयदष्टादेवताभ्यो नमः स्थापयामि पूजयामि नक्षत्र नाम्ना श्रवण नक्षत्र नाम्ना वाहयामि स्थापयामि पूजयामि व्यावहारिक नाम्ना वाहयामि स्थापयामि पूजयामि नामत्रयदष्टादेवताभ्यो नमः लं पृथ्वीत्वात्मने गन्धं समर्पयामि परिकल्पयामि हवाकाशतत्त्वात्मने पुष्पं परिकल्पयामि वायुस्तत्त्वात्मने धूपं परिकल्पयामि लं तेजस्तत्त्वात्मने दीपं परिकल्पयामि वम् अमृततत्त्वात्मने अमृतनैवेद्यम् अमृततत्त्वात्मने नामत्रयदष्टादेवताभ्यो नमः अमृतनैवेद्यं समर्पयामि ॐ भवस्वः तत्सर्वदेवरेण्यं मृत्योदेवस्मिन् अधिष्ठानदेवताभ्यो नमः क्षीरनिवेदयामि ॐ गणाय स्वाहा ॐ बाणाय स्वाहा ॐ यानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा नामत्रयदष्टादेवताभ्यो नमः ताम्बूलादि सर्वभूतान पूजां समर्पयामि अनेन नामत्रयदष्टादेवताभूतेन भगवान् सर्वात्मकः करो सर्वन्द्रिय परमेश्वरार्पणमस्तु मासनाम्ना जनार्दन नाम धृत्वा दीर्घायुष्मान् भव सदायुष्मान् भव वर्धस्व नक्षत्र नाम्ना श्रवणा नक्षत्र नाम धृत्वा दीर्घायुष्मान् भव सदायुष्मान् भव वर्धस्व व्यावहारिक नाम्ना दीर्घायुष्मान् भव सदायुष्मान् भव वर्धस्व घृतनिष्ठपत्या हस्यवज्रांग नाम धृत्वा दीर्घायुष्मान् भव सदायुष्मान् भव वर्धस्व घृतनिष्ठपत्या हिरण्यघृतममृतकं हिरण्यममृता देवायुष्टपति अमृतवाक्यमले पलिकी अमृतहारमले भक्षिंची दीर्घायुष्मान् भव सदायुष्मान् भव वर्धस्व दीर्घायुष्मान् भव सदायुष्मान् भव वर्धस्व धृतनिष्ठो शतमानं भवति शतायुः पुरुषस्तेन्द्रिय आयुष्येन्द्रिये नामकरणं मुहूर्तस्य मुहूर्तोऽस्तु अस्य पशुदाङ्गना सम्मानम् अन्नप्राशनेन कर्मणा सद्दुष्करिष्ये कस्य पशुदाङ्ग सम्मानम् अन्नप्राशनेन कर्मणा सद्दुष्करिष्ये परिकल्पयामि ॐ भवस्वः ओम बोल भवस्वः संगमे तस्मात् यस्मिन् हरियाण प्रचोदयात् सत्यं वर्धयामि नवदेवताभ्यो नमः कदने बलानिवेदयामि ओम प्राणाय स्वाहा ओम उदानाय स्वाहा ओम यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये देवानीं समर्पयामि अमृतानि मे प्रधानमते उत्तराबोधनं समर्पयामि हस्तो वृक्षालयामि पादो वृक्षालयामि रुद्धादिवनेव समर्पयामि नवदेवताभ्यो नमः ताम्बूलादि सर्वोपचार पूजां समर्पयामि भागं देवेभ्यो अधिगता ध्यायन् प्रचन्द्रमा चरति दीर्घमायुः नमो नमो भवदयाय मानोन्धाय ओम उद्धृताशिवराहेण कृष्णेन सदबाहुना मृत्तिके हनमे पापं यन्मया दुष्कृतं कृतं मृत्तिके ब्रह्मदत्तासिकास्य वेनाभिमन्त्रिता मृत्तिके देहमे पुष्टं वय सर्वं प्रतिष्ठितं मृत्तिके प्रतिष्ठिते सर्वं तन्मे विद्मृत मृत्तिके तया हतेन पापेन गच्छामि परमां गतिम् या जातावोषधय पात्रेण धान्यानि मिश्रित्य शीलेन प्रक्षाल्य उद्धृता शिवराहेण कृष्णेन सदबाहुना मृत्तिके हनमे पापं यन्मया दुष्कृतं कृतं मृत्तिके ब्रह्मदत्तासिकास्य वेनाभिमन्त्रिता या जातावोषधयैत्यनुवाकेन कांस्य पात्रेण
धान्यानि मिश्रित्य क्षीरेण प्रक्षाल्य ओम या जातावोषधयो देवेभ्यस्त्रियुगं पुरां मन्दामि बभ्रूणामहं शतं धामानि सप्तजा शतं वो अम्बधामानि सहस्रमुतवोरुहः अश्वायवसदक्रत्वो यूयमिमं मे अगतं कृता पुष्पावती प्रसूपती फलनीलफलावता अश्वायवसदित्परेर्विरुधः पारयिष्णवः ब्रह्मजज्ञानं प्रजापतेन त्वदेतानि मध्यमबालिकायां ब्रह्मजज्ञानं प्रथमं पुरस्तात्पसी मतस्सुरजो देन आवः समुद्रया उपमा अस्य विष्टाः सतश्च यो निमसतश्च विवः ॐ यत इन्द्रभयामहे यत इन्द्रभयामहे ततो नो भगवन्ते भगवन् जगदवदन्न उदयासुषोग्रोधिः यमाय सोमगं धरुष यमाय जुहोता हविः यमगं हयज्ञोगं छद्यग्निसूतो अलङ्कृतः इमं मे वरुणश्व देहमत्याजनुडयान् तवामवस्युराचके तत्पायामि ब्रह्मणावन्त सोमो धेनुगं सोमो अर्वन्त भासगं सोमो वीरङ्कर्मण्यं ददमेदन्नरमूर्तये तया हतेन पापेन गच्छामि परमां गतिम् ओम मध्ये ब्रह्माणं प्रजापतिं हिरण्यगर्भं चतुर्मुखं मध्ये ब्रह्माणं प्रजापतिं हिरण्यगर्भं चतुर्मुखं ओम आपोहिष्ठावयो भवस्तान ऊर्जे दधातना महेरणाय दक्षते योगस्तिमितमोरहस्तस्य भादिगदेहनः उषदीरवमातरः तस्मात् ऊर्जे दधातना महेरणाय दक्षते योगस्तिमितमोरहस्तस्य भादिगदेहनः उषदीरवमातरः तस्मारङ्गमामभोयस्य क्षया याज्ञवथ आपो जनयथानः अपवित्रं पवित्रो वा सर्वावस्थादिनो विना यस्परेत् पुण्डरीकाक्षं सवाक्याभ्यन्तरश्रुतिः हिरण्यवरम् यमं वैवस्वतं पितृपतिं धर्मराजं आवाहयामि स्थापयामि पूजयामि वरुणं प्रदेशसम् अपापतिं स्वरूपिणम् आवाहयामि स्थापयामि पूजयामि शशनं निशाकरं चन्द्रकं सोममावाहयामि स्थापयामि पूजयामि पंचबालिका अधिष्ठानदेव सदाराः सत्यवत्याख्या विश्वे देवाः प्रियन्ताम् अष्टदेवताः नान्दी पितामह नान्दी प्रपितामह पितामह पितरः गोत्राः नामधेयाः सत्यवत्यवाक्य विश्वे देवाः देशान् भूतो ब्राह्मणान् बोधयिष्ये प्रियन्ताम् मदन्तो एव शोभनदेवताः मम कुमारस्य उपनयनपर्यन्तं स्नातकपर्यन्तं विवाहपर्यन्तं आगच्छ सुखेन निवसन्तु मां रक्षन्तु गिरयेः अधितयेः सरस्वत्येः यादास्तं विपरीतना शास्त्राणि ओम सुमंगलेरियं मधुरिमं सौभाग्यवस्तं विपरे आवाहयामि लवकुलवेदवात्मने गन्धं समर्पयामि महामागात्मने अष्टं प्रकल्पयामि यं वायुस्वत्वात्मने लवकुलवेदनं प्राणाय स्वाहा प्राणाय स्वाहा व्यानाय स्वाहा प्राणाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये देवाय समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि मुखा आचमनीयं समर्पयामि देवताभ्यो महादानोलादि सर्वोपचार पूजां समर्पयामि परमं पवित्रं प्रजापते यत्सहजं तस्तात् आयुष्यम् अग्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः
భోజనార్థే సవస్త్ర తండుల సదక్షిణ తాంబూల శతాయ పురుషస్వేంద్రియ అక్షత్రవేద ఆయుష్కేవేంద్రియే ప్రతిష్టతి తాంబూలం తుభ్యమహం సంప్రదతే నమః. శతమాన్ భవతి శతాయ పురుషస్వేంద్రియ ఆయుష్కేవేంద్రియే ప్రతిష్టతి సమో నమస్కృపాకం సురే విష్ణుర్విష్ణుర్విష్ణుర్విష్ణుర్విష్ణుర్విష్ణుః. सुप्रजा इति दक्षिणे कर्णे जपति अयं मुहूर्तः शुभमुहूर्तो अस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु बोलो प्राणस्य ब्रह्मचर्य अस्मि
अर्धे स्नातक व्रताख्यम कर्म ब्रह्मचर्य व्रतलोप प्रायश्चित्त अर्धे स्नातक व्रताख्यम कर्म करिष्ये। पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। नमो गणपतये नमः प्रभवतये नमस्ते स्तुरम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। स्नातकवताङ्गकुबेरा रक्षार्थं रक्षाबन्धनं करिष्ये। सर्वासमृद्धिरुद्धयो हिरण्येस्मिन् समाहिता स्वाहा सुनमहं हिरण्यस्य विदुर्विरामान्तभैषुं तं मा हिरण्यवर्त्यसं पुरुषप्रियं कुरु स्वाहा प्रियं मा देवेषु कुरु प्रियं मा ब्रह्मणे कुरु प्रियं विश्वेषु शूद्रेषु प्रियं राजसु मा कुरु स्वाहा यातिरस्तीनिपत्यसेहं विधरणी इति तान्मारुकस्य धारयाजते संप्राधनी देव्यै स्वाहा राजस्कोशमोद्भिद्यम् इदगं हिरण्यं जैत्वयायामि शतां माकु स्वाहा उच्चैर्वादिमुखराजसत्रासाहं धनञ्जयं सर्वाः समृद्धिरुद्धयो हिरण्येश्वरं समाहिता स्वाहा सुनमहं हिरण्यस्य विदुर्विरामान्तभैषुं तं मा हिरण्यवर्त्यसं पुरुषप्रियस्तीनिपत्यसेहं विधरणी इति तान्तारुकस्य धारयाजते संसाधनी देव्यै स्वाहा प्रसादन्ये देव्यै स्वाहा सम्राजन्यविराजन्याभिश्रीर्यातनो गृहे लक्ष्मीराष्ट्रस्यया मुखे तया मासकं सृजामसि स्वाहा देवसमेत प्रासादी आयुष्यं वत्यस्यकं सुवीर्यकं राजस्पोषमोद्भिद्यं
इदगं हिरण्यं जैत्रयायामि शतां वा समृद्धिरुद्धयो हिरण्येस्मिन् समाहिताः सुनमहं हिरण्यस्य विदुरिव नामाग्रभेशं तम्मा हिरण्यवर्त्यसं पूरुषं प्रियं कुरु प्रियं मा देवेषु गुरु प्रियं मा ब्रह्मणे कुरु प्रियं विश्वेषु शूद्रेषु प्रियं राजसु मा कुरु यातिरस्ति निपद्यसेहं विधरमि इति तान्त्वा घृतस्य धारयामि सुधारणी देव्यै प्रसादं ये देव्यै सम्राजं च विराजं चाभिष्टेर्यातनो हिरण्यस्य विदुरिव नामाग्रभेशं तम्मा हिरण्यवर्त्यसं पूरुषं प्रियं कुरु प्रियं मा देवेषु गुरु प्रियं मा ब्रह्मणे कुरु प्रियं विश्वेषु शूद्रेषु प्रियं राजसु मा कुरु यातिरस्ति निपद्यसेहं विधरणी इति तान्त्वा घृतस्य धारयाधिजे सम्राधनी देव्यै प्रसादं ये देव्यै सम्राजं च विराजं चाभिश्रीर्यातनो गृहे लक्ष्मीराष्ट्रस्य मुखे दयामासकं सुधामसि अवच्चसा పసుపు కుంకుమ కూడా ఇక్కడే ఉంది కూడా పెట్టేసుకున్నాను బెల్లం उत्तरम भाई बराबर फोटो लेंगे भैया परेशान हो गया मैं जाओ जाओ थोड़ा उधर नहीं सैलरी भी लिए इंक्रीमेंट भी लिए कुछ मैडम थोड़ा पीछे आपका काम शूट खराब हो ब्रह्मचर्योः चतुष्टयः काशीयात्रा गमिष्यामि अनुज्ञां देहि मे शुभाम् अनुज्ञां देहि मे शुभाम् अनुज्ञां देहि मे शुभाम् काशिकं ब्रह्मचर्योः
नमन्वेनं देवा देवायेनं नमन्वेनं देवाः येनं देवा देवायेनं देवा बुध्यन्ते बुध्यन्ते देवायेनं देवा बुध्यन्ते देवा बुध्यन्ते बुध्यन्ते देवा देवा बुध्यन्ते बुध्यन्त इति बुध्यन्ते शतमानं भवति शतायुः पुरुषस्तेन्द्रियाय शिवेन्द्रिये प्रतिष्ठते रोचनो रोचमानः शोभनः शोभमानः कल्याणः भवति शतायुः पुरुषस्तेन्द्रियाय शिवेन्द्रिये प्रतिष्ठते गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजमय्यासीरस्तु मयि देवहूतिः दैव्या होतारा वनिषन्त पूर्वेरिष्टास्याम तनुवा सुवीराः मह्यं यजन्तमयानि हव्याकूतिः सत्या मनसो मे अस्तु येनो मानिकान् कथमच्चनाहं विश्वे देवासो अधिवोचतामे देवी शरुर्वीरुर्न कृणोत विश्वे देवास इह वीरयध्वम् महास्महि प्रजयामाहनो भिन्मागधामद्विषते सोमराजन् अग्निर्मन्यन् प्रतिदधन् पुरस्तादद्धो गोपाः परिपाहिनस्त्वम् अत्यञ्जो यन्त्रिपुतः पुनस्ते महिषान् चित्तं प्रबुधा विनेसतु धाधातॄणां भुवनस्य यस्पतिर्देवकं सवितारमभिमादिशाहम् इमं यज्ञमस्मिनो वा बृहस्पतिर्देवापान् यजमानं यद्धात्
उरुव्यजानो महिषः सन्मयकं सदस्मिन् हवे पुरुहूत पुरुक्षो सन प्रजाये हरियस्वप्रेन्द्रमानो रीरिषोमापराधाः येन सपत्नापदे भवन्विन्द्राग्निभ्यामवबाधामहेतान् असवो रुद्रादित्यानुपरिस्पृशमोग्रं चेत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्धनजिजस्वजिद्यः इमन्नो यज्ञं विहवेजुजस्वास्य कुर्मो हरिवो मेदिनं त्वा देवी वह्वये श्रियम् पुष्पावती प्रसूवतिष्ठाङ्गलेशनी ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियम् मैं भव्यं परममन्नाद्यं वीर्यं तेनाहं मधुमोधव्येन परमेनान्नाद्येन वीर्येण परमो ईशनीम् ईश्वरेगं सर्वभूतानां तामिहोपह्वये श्रियम् पुष्पावती प्रसूवती फलनीलपावुताम् अस्वायव सविद्वरेर्वेरुधः पारयिष्णवः थोड़ा टेका लेंगे बट सुमंगलेयं मधुरिमागं समेत पश्वता सौभाग्यं यस्य दत्ताय यास्तं विपरेतना ओम यो वेदां ब्रह्मणो वेदामृतेनामृताम्बरे तस्मै ब्रह्मच ब्रह्माजाय कीर्तिं प्रजां ददुः सुमंगलेयं मधुरिमागं समेत पश्यता सौभाग्यमस्य दत्ताय यास्तं विपरेतना यन्मधुमोमदं यं परममन्नाद्यं वीर्यं तेनाहं मधुमोमधव्येन परममन्नाद्येन वीर्येण परमोन्नादो मधव्यो सकां नित्यपुष्टाङ्करीशनी ईश्वरीगं सर्वभूतानां गन्धर्वोपह्वये श्रियम्
प्रेजेंट करना था, सबको मिल गया ना? नोबडी इज लेफ्ट। बोलिए, मतलब बिना झिझक के बोलिए, ऐसे मानेंगे बस। स्रस्तास्यामलकायकानुजगदाय इन्द्रनीलायिताः मुक्तास्ता सुबुधा भवन्तु भवतां श्रीरामवैवाहिकाः। श्रीरामपत्नी जनकस्य पुत्री सीताङ्गना सुन्दरकोमलाङ्गी भूगर्भजाता भुवनैकमाता वधूवराभ्यां वरदा भवन्तु। श्रीरस्तु शुभमस्तु अविघ्नमस्तु। శ్రీ చివుకుల వారి వివాహ మహోత్సవ ఆహ్వాన శుభపత్రిక శ్రీమతి అండ్ శ్రీ చివుకుల సత్యనారాయణ శ్రీమతి చివుకుల ఉమాదేవి గారి వ్రాయ శుభలేఖార్థములు స్వస్తి శ్రీ చాంద్రమాన శ్రీ శుభకృత్నామ సంవత్సర మార్గశిర మాస బహుళ దశమి ఆదివారము అనగా 18/12/2022 ఉదయం 11:34 చిత్తా నక్షత్రయుక్త కుంభలగ్న పుష్కరాంశ సుముహూర్తమున మా పుత్రిక చిరంజీవి లక్ష్మీ సౌభాగ్యవతి అపర్ణని శ్రీ ఏవి సుకుమారన్ శ్రీమతి ఉషా నాయర్ గారి జ్యేష్ఠ పుత్రుడు చిరంజీవి సుశాంత్కు ఇచ్చి హైదరాబాద్ ఏఎస్ రావు నగర్ నందుగల అనుపురం కమ్యూనిటీ హాల్లో వివాహం జరిపించుటకు దైవజ్ఞులు సుముహూర్తము నిశ్చయించినారు. కావున తామెల్లరూ సకుటుంబ సపరివార సమేతముగా విచ్చేసి మా మదర్పిత చందన నూతన వధూవరులను ఆశీర్వదించి మా మదర్పిత చందన తాంబూలాది సత్కారములు స్వీకరించి మా ఆతిథ్యమును స్వీకరించి మమ్మల్ని ఆనందింపజేయ ప్రార్థన. ఇవియే మా అనేక శుభలేఖార్థములు. ఇట్లు శ్రీ చివుకుల సత్యనారాయణ శ్రీమతి చివుకుల ఉమాదేవి గారి దంపతులు లక్ష్మీ సౌభాగ్యవతి అపర్ణను మీ కుమారుడు సుశాంత్కి ఇచ్చి పెద్దలు దైవజ్ఞులు సమక్షములో నిశంబ బంధుమిత్ర సపరివార సమేతముగా విచ్చేసి మా మదర్పిత చందన తాంబూలాది సత్కారములు స్వీకరించి నూతన వధూవరులను ఆశీర్వదించి మమ్మల్ని ఆనందింపజేయ ప్రార్థన. ఇదియే మా అనేక శుభలేఖార్థములు. నేను చెప్పిన భావం హిందీలో చెప్పండి వాళ్ళకి.
संप्रोक्षयामि पुष्पमालिका अलंकृतयामि विघ्नेश्वरो विघ्नविधूरकारी निर्विघ्नकार्येषु फलं सुसिद्धम् विघ्नेवाह महोत्सव आह्वान शुभपत्रिका श्रीमती एंड श्री सुकुमारन श्रीमती उषा नायर रायु शुभलेखार्थमुलु स्वस्ति श्री चांद्रमान श्री शुभकृत नाम संवत्सर మార్గశిర మాస బహుళ దశమి ఆదివారము తేదీ 18/12/2022 ఉదయము 11:34 చిత్తా నక్షత్రయుక్త కుంభలగ్న పుష్కరాంశ సుముహూర్తమన మా జ్యేష్ఠ పుత్రుడు చిరంజీవి సుశాంత్కి శ్రీ చివుకుల సత్యనారాయణ శ్రీమతి ఉమాదేవి గార్ల పుత్రిక చిరంజీవి లక్ష్మీ సౌభాగ్యవతి అపర్ణని ఇచ్చి హైదరాబాద్ ఏఎస్ రావు నగర్ నందుగల అనుపురం కమ్యూనిటీ హాల్లో వివాహం జరిపించుటకు దైవజ్ఞులు సుముహూర్తమును నిర్ణయించినారు కావున తామెల్లరూ సకుటుంబ సపరివార సమేతముగా విచ్చేసి నూతన వధూవరులను ఆశీర్వదించి మా ఆతిథ్యమును స్వీకరించి మమ్మల్ని ఆనందింపజేయగలని ప్రార్థన. ఇవియే మా అనేక శుభలేఖార్థములు. ఇట్లు శ్రీ ఏవి సుకుమారన్ శ్రీమతి ఉషా నాయర్. బావుగారు మీరు కోరిన విధముగా వివాహమునకి అంగీకారము తెలుపుతున్నాము. మీరు వివాహమునకు అంగరంగ వైభవముగా ఏర్పాటు చేయవలసిందిగా మా ప్రార్థన.
వచ్చింది కదా అవకాశం, ఓ మంచి మాట అనుకుందా, ఎందుకు ఆలస్యం, అందర్నీ రమ్మందా. సంగీతంలో సాపసా రాకపోతే ఏం లోట, సంతోషంలో హైలెస్సా అంటే ఏదో పొరపాట. అటెన్షన్ ఎవ్రీబడీ సరదాగా చెయ్యాడండి, ABCD చాలండి, ఎనీబడీ కెన్ డాన్స్ అండి. సంగీతంలో సాపసా రాకపోతే ఏం లోట, సంతోషంలో హైలెస్సా అంటే ఏదో పొరపాట. ఏ ఆనందమంటే పైనేదో లేదే, మనలోనే దాగుంది, చిరునవ్వు దీపం వెలిగించి చూస్తే మనకే తెలుస్తుంది. పాట పాట హలో అంటే ఆలోచిస్తూ ఎటో చూడకు, సరే అనగా సాగులెందుకు. ఏ పూటంటే ఆ పూటే, ఏ చోటంటే ఆ చోటే, హ్యాపీగా ఉండాలంటే ఉండాలనుకోవాలంటే. हो మెరుపల్లే మెరిసి ఉరుమల్లే ఉరుమి వానల్లే కురిసావే, నిజమా లేదా కల. హో గొడుగల్లే తడిసి వరదల్లే ఉరికి నీలోకే దూకానే, నాలోంచి నేనే ఇలా